देवानवजनयन्त देवास्तां विश्वरूपाः प्रचोदन्ति सानो मन्त्रेषु यन्त्वहानाभ्ये वर्वाकस्कानवधुष्णयितो अयं मुहूर्तस्तु मुहूर्तोऽस्तु ॐ शिवो नाम रूपाभ्यां या देवी सर्वमङ्गलादयो संस्मरणार्थं सां सर्वतो जयमङ्गलं तदेव लग्नं तुलं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे तेन्द्रियं स्मरामि यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्योद्धोतर्ध्वानीतिर्मतिर्मम मुनिर्गणकल्याणभागं यत्प्रजायते गृहस्थमजनित्यं प्रजां शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृस्तो भगवान् मङ्गलायतनं हरि यावस्तेषां येषां तस्तेषां परामरः येषां निकर्ष्यामोहयस्त्वजनार्दनः आपरामहर्तारं लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं शुभकष्टे गन्धश्चकलो हरिकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षः पानचन्द्रोगजाननः वक्रतुण्डश्चतुर्गणो हेरम्बस्कन्दपूर्वजः षोडशैकानामानि यः पठेत् सृजानवि विद्यारम्भे प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्मिन् जायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यस्वरासुरैः सर्वविघ्नारस्तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते श्री लक्ष्मीनारायणाभ्यां नमः वामहेश्वराभ्यां नमः वामी हिरण्यगर्भाभ्यां नमः श्रीवृन्दराभ्यां नमः अरुन्धतीवरिष्ठाभ्यां नमः श्री सीतारामाभ्यां नमः सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमो नमः मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव आगम्य ओम गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः श्रीकेशाय नमः कनाभाय नमः दामोदराय नमः ओम चंद्रशनाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः युद्धाय नमः पुरुषोत्तमाय नमः ओम अशोक्षजाय नमः नारसिंहाय नमः शिवाय नमः जनार्दनाय नमः ओम उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः विष्णुभद्रशाजाय एते मुखकारकाः एतेषामपि रौधीनां ब्रह्मकर्मसमारभे शुभांशुदयार्थं शुभेशुभने मुहूर्ते प्रभुदेव्यां जम्बूद्वीपे भारतवर्षे भद्रगङ्गे वेदोदक्षिणदिग्भागे श्रीशैलस्य वायव्योत्तरदेशे कृष्णागोदावरीयोर्मध्यदेशे श्रीभुवनेश्वरी देवालये संस्कृतिवरां ब्राह्मणः हरिहरसन्निधौ ब्रह्मणः देवराख्ये श्वेतवराः कल्पेवैव स्मृतमन्त्रैकलिङ्गे प्रथमपादे अस्मिन् वर्तमानं व्यावहारिकशान्त्रमाणेन स्वस्ति श्रीप्लवनाम संवत्सरे दक्षिणायने इमं ततो पौष्यमासे शुक्लपक्षे तृतीयायां भौमवासरे शुभनक्षत्रे शुभयोगे शुभकरणे विशेषप्रतिष्ठायां शुभऋतौ अस्मिन् देशे स्थितानां ब्राह्मणानां सर्ववर्णानां सर्वेषां भक्तजनानां च सर्वोत्कर्षान्त्यर्थं प्राञ्जलाष्टग्राम यजमानार्चकाचार्य साचकवर्धारकाभिवृद्ध्यर्थं कौण्डिन्यसगोत्रोद्भवस्य गङ्गाधर्माशरणमधीस्य धर्मज्ञ ललितानीनां दीनायाः सर्वमस्य हरितसगोत्रोद्भवस्य वेङ्कटेश्वरशरणमधीस्य धर्मज्ञ पुष्पलतानां दीनायाः सर्वमस्य श्रीवत्सगोत्रोद्भवस्य बाबाराम शरणमधीस्य धर्मज्ञ तारानामधीनायाः सर्वमस्य वसुगोत्रोद्भवस्य चक्रवाणामधीस्य धर्मज्ञ चन्द्रनामधीनायाः सर्वमस्य उत्सुगोत्रोद्भवस्य चन्द्रशेखरनामधीस्य धर्मज्ञ हिमादिनामधीनायाः सर्वमस्य वसुगोत्रोद्भवस्य गिरिधरनामधीस्य धर्मज्ञ राधिकानामधीनायाः सर्वमस्य जलरक्तिगोत्रोद्भवस्य माधवरामनामधीस्य धर्मज्ञ माधवीनामधीनायाः सर्वमस्य गौरी महर्षिगोत्रोद्भवस्य चन्द्रशेखरनामधीस्य धर्मज्ञ वीरश्रीनामधीनायाः सर्वमस्य सुवर्णसगोत्रोद्भवस्य सारङ्गाचार्यनामधीस्य धर्मज्ञ चन्द्रकलानामधीनायाः सर्वमस्य श्रीवत्सगोत्रोद्भवस्य सीतालक्ष्मीनामधीनायाः सर्वमस्य हरितसगोत्रोद्भवस्य रामो बन्धुकरनामधीस्य धर्मज्ञ ललितानामधीनायाः सर्वमस्य पवनमहर्षिगोत्रोद्भवस्य गिरीशलिङ्गनामधीस्य धर्मज्ञ वीरलक्ष्मीनामधीनायाः सर्वमस्य मुदुगोत्रोद्भवस्य चन्द्रभावनामधीस्य धर्मज्ञ लक्ष्मीनामधीनायाः सकुटुम्बस्य वसुगोत्रोद्भवस्य
गोत्रोद्भवस्य सत्यनारायणामधेयस्य धर्मज्ञा श्रीशानामधेयायाः सर्वकुटुम्बस्य वसुगोत्रोद्भवस्य नवीनामधेयस्य धर्मज्ञा सौजन्यानामधेयायाः सर्वकुटुम्बस्य काश्मीरगोत्रवती श्यामलानामधेयवती सपुत्रस्य तेजनामधेयस्य कणवसगोत्रोद्भवस्य प्रशान्तनामधेयस्य धर्मज्ञा तन्मयीनामधेयायाः सर्वकुटुम्बस्य कौण्डिन्यगोत्रोद्भवस्य वेणुमाधवनामधेयस्य धर्मज्ञा शैलजानामधेयायाः सर्वकुटुम्बस्य गेहेर्ब्रह्मत्वारि गर्गगोत्रोद्भवस्य तुलजारामनामधेयस्य धर्मज्ञा अनितावायनामधेयायाः सर्वकुटुम्बस्य वेनकुलगोत्रोद्भवस्य श्रीनिवासनामधेयस्य धर्मज्ञा लक्ष्मीनामधेयायाः सर्वकुटुम्बस्य श्रीक्षेत्रगोत्रोद्भवस्य नागेश्वरनामधेयस्य धर्मज्ञा सन्तोषनामधेयायाः सर्वकुटुम्बस्य गुरुकण्ठगोत्रोद्भवस्य पुरुषोत्तमरामनामधेयस्य धर्मज्ञा विनीलानामधेयायाः सर्वकुटुम्बस्य चन्द्रगोत्रोद्भवस्य विप्लवनामधेयस्य धर्मज्ञा अजयानामधेयायाः सर्वकुटुम्बस्य वत्सलगोत्रोद्भवस्य राधा कृष्णजन्मनामधेयस्य धर्मज्ञा स्वरूपानामधेयायाः सर्वकुटुम्बस्य मुनिलगोत्रोद्भवस्य इलयनामधेयस्य धर्मज्ञा राजेश्वरीनामधेयायाः सर्वकुटुम्बस्य आरविलगोत्रोद्भवस्य वेङ्कटरामारावनामधेयस्य धर्मज्ञा रेखानामधेयायाः सर्वकुटुम्बस्य अपारगोत्रोद्भवस्य वीरुनायकनामधेयस्य धर्मज्ञा रमादेवीनामधेयायाः सर्वकुटुम्बस्य वसुगोत्रोद्भवस्य नरसेनामधेयस्य धर्मज्ञा स्वरूपानामधेयायाः सर्वकुटुम्बस्य बिम्बालगोत्रोद्भवस्य प्रभाकरनामधेयस्य धर्मज्ञा सरस्वतीनामधेयायाः सर्वकुटुम्बस्य वसुगोत्रोद्भवस्य दिशिविशिनयनामधेयस्य धर्मज्ञा मन्दिरानामधेयायाः सर्वकुटुम्बस्य पक्षिपालगोत्रोद्भवस्य गङ्गेनामधेयस्य धर्मज्ञा सन्ध्यारायणामधेयायाः सर्वकुटुम्बस्य भृगुमहर्षिगोत्रोद्भवस्य सुरेन्द्रनामधेयस्य धर्मज्ञा पद्मानामधेयायाः सर्वकुटुम्बस्य भरद्वाजगोत्रोद्भवस्य श्रीकृष्णमोहननामधेयस्य धर्मज्ञा सौजन्यानामधेयायाः सर्वकुटुम्बस्य तोडगलगोत्रोद्भवस्य वेणुगोपालनामधेयस्य धर्मज्ञा प्रियाङ्कानामधेयायाः सर्वकुटुम्बस्य वसुगोत्रोद्भवस्य मोहनरेड्डिनामधेयस्य धर्मज्ञा रवीनामधेयायाः सर्वकुटुम्बस्य शनगलगोत्रोद्भवस्य श्रीधरेड्डिनामधेयस्य धर्मज्ञा राजलक्ष्मीनामधेयायाः सर्वकुटुम्बस्य गलगलगोत्रोद्भवस्य सुधाकररावनामधेयस्य धर्मज्ञा विनोदादेवीनामधेयायाः सर्वकुटुम्बस्य अक्षन्तरगोत्रोद्भवस्य अनिलकुमारनामधेयस्य धर्मज्ञा स्वप्नानामधेयायाः सर्वकुटुम्बस्य वेणुवाकरगोत्रोद्भवस्य रवीन्द्रनामधेयस्य धर्मज्ञा श्रीरानामधेयायाः सर्वकुटुम्बस्य दिव्यरिषट्टगोत्रोद्भवस्य रविकुमारनामधेयस्य धर्मज्ञा ज्योतिनामधेयायाः सर्वकुटुम्बस्य निरकटगोत्रोद्भवस्य महेन्द्ररावनामधेयस्य धर्मज्ञा मालतीनामधेयायाः सर्वकुटुम्बस्य वसुगोत्रोद्भवस्य प्रवीकुमारनामधेयस्य धर्मज्ञा सुचितानामधेयायाः सर्वकुटुम्बस्य उपालगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य धर्मज्ञा लक्ष्मीनामधेयायाः सर्वकुटुम्बस्य वेणुकुलगोत्रोद्भवस्य कोण्डालनामधेयस्य धर्मज्ञा शैलजानामधेयायाः सर्वकुटुम्बस्य उच्चगलगोत्रोद्भवस्य राजेशकुमारनामधेयस्य धर्मज्ञा कवलिनामधेयायाः सर्वकुटुम्बस्य ज्ञानकुलगोत्रोद्भवस्य वंशीधरनामधेयस्य धर्मज्ञा अनितानामधेयायाः सर्वकुटुम्बस्य उपकुलगोत्रोद्भवस्य रामरेड्डिनामधेयस्य धर्मज्ञा सरजानामधेयायाः सर्वकुटुम्बस्य वसुगोत्रोद्भवस्य लक्ष्मीनरसेनामधेयस्य धर्मज्ञा पद्मावतीनामधेयायाः सर्वकुटुम्बस्य भृगुमहर्षिगोत्रोद्भवस्य शिवकृष्णमोहननामधेयस्य धर्मज्ञा सौजन्यानामधेयायाः सर्वकुटुम्बस्य तोडगलगोत्रोद्भवस्य वेणुगोपालनामधेयस्य धर्मज्ञा प्रियाङ्कानामधेयायाः सर्वकुटुम्बस्य कौण्डिन्यगोत्रोद्भवस्य श्रवणकुमारनामधेयस्य धर्मज्ञा सुरजानामधेयायाः सर्वकुटुम्बस्य आत्मैन्द्रगोत्रोद्भवस्य श्रीनिवासरावशरवणामधेयस्य धर्मज्ञा कल्याणनामधेयायाः सर्वकुटुम्बस्य पुण्यवालगोत्रोद्भवस्य भूमिरेड्डिनामधेयस्य धर्मज्ञा स्रवन्तिनामधेयायाः सर्वकुटुम्बस्य शिवगोत्रोद्भवस्य सुगन्धनामधेयस्य धर्मज्ञा अनितानामधेयायाः सर्वकुटुम्बस्य श्रीवत्सगोत्रोद्भवस्य मोहनरावनामधेयस्य धर्मज्ञा शोभारायणामधेयायाः सर्वकुटुम्बस्य कौण्डिन्यगोत्रोद्भवस्य श्रीनिवासशरवणामधेयस्य धर्मज्ञा रमादेवीनामधेयायाः सर्वकुटुम्बस्य काश्मीरगोत्रोद्भवस्य वेङ्कटेशनामधेयस्य धर्मज्ञा सन्तोषेनामधेयायाः सर्वकुटुम्बस्य भिक्षुमहर्षिगोत्रोद्भवस्य प्रवीणकुमारनामधेयस्य धर्मज्ञा पूर्णिमानामधेयायाः सर्वकुटुम्बस्य त्वदगजगोत्रोद्भवस्य कृष्णमूर्तिनामधेयस्य धर्मज्ञा कन्याकुमारनामधेयायाः सर्वकुटुम्बस्य अक्षयऋषिगोत्रोद्भवस्य वेणुनामधेयस्य धर्मज्ञा समदानामधेयायाः सर्वकुटुम्बस्य मौद्गल्यगोत्रोद्भवस्य सूर्यनारायणशर्मनामधेयस्य धर्मज्ञा सुभलक्ष्मीनामधेयायाः सर्वकुटुम्बस्य अक्षयऋषिगोत्रोद्भवस्य सुरकुमारनामधेयस्य धर्मज्ञा ज्योत्स्नानामधेयायाः सर्वकुटुम्बस्य अक्षयऋषिगोत्रोद्भवस्य प्रवीणनामधेयस्य धर्मज्ञा नीरजानामधेयायाः सर्वकुटुम्बस्य व्यासमहर्षिगोत्रोद्भवस्य
वेङ्कटेश्वरनामधेयस्याधर्मज्ञा रजनामधेयायाः सर्वकुटुम्बस्य वेदमातमहर्षगोत्रोद्भवस्य रमेशनामधेयस्याधर्मज्ञा श्रीदेवीनामधेयायाः सर्वकुटुम्बस्य हरिन्द्रगोत्रोद्भवस्य नागप्रभाकरशास्त्रनामधेयस्याधर्मज्ञा कवितानामधेयायाः सर्वकुटुम्बस्य पामुलगोत्रोद्भवस्य अशोकरेड्डिनामधेयस्याधर्मज्ञा कलाविनामधेयायाः सर्वकुटुम्बस्य वसुरगोत्रोद्भवस्य सारङ्गपाणनामधेयस्याधर्मज्ञा विजयलक्ष्मीनामधेयायाः सर्वकुटुम्बस्य वेदवानगोत्रोद्भवस्य गोवर्धन्त्रिनामधेयस्याधर्मज्ञा रजितानामधेयायाः सर्वकुटुम्बस्य विपर्लगोत्रोद्भवस्य प्रशान्तरावनामधेयस्याधर्मज्ञा नवतानामधेयायाः सर्वकुटुम्बस्य विपर्लगोत्रोद्भवस्य प्रज्ञानामधेयस्याधर्मज्ञा श्वेतानामधेयायाः सर्वकुटुम्बस्य विपर्लगोत्रोद्भवस्य पवित्रनामधेयस्याधर्मज्ञा अर्पितानामधेयायाः सर्वकुटुम्बस्य रीचन्द्रगोत्रोद्भवस्य किशनरावनामधेयस्याधर्मज्ञा श्रीलतानामधेयायाः सर्वकुटुम्बस्य शरद्गोत्रोद्भवस्य पूर्णचन्द्रनामधेयस्याधर्मज्ञा श्रीरानामधेयायाः सर्वकुटुम्बस्य वल्लभानगोत्रोद्भवस्य विजयलक्ष्मीनामधेयायाः सर्वकुटुम्बस्य भगवानगोत्रोद्भवस्य गणपतिर्षामधेयस्याधर्मज्ञा पत्रयानामधेयायाः सर्वकुटुम्बस्य आश्रितगोत्रोद्भवस्य प्रकाशनामधेयस्याधर्मज्ञा सुधानामधेयायाः सर्वकुटुम्बस्य परिवारगोत्रोद्भवस्य रामगुरुनामधेयस्याधर्मज्ञा सुजातानामधेयायाः सर्वकुटुम्बस्य लोहितगोत्रोद्भवस्य शरच्चन्द्रनामधेयस्याधर्मज्ञा हर्षदानामधेयायाः सर्वकुटुम्बस्य काश्यपगोत्रोद्भवस्य प्रवीरकुमारनामधेयस्याधर्मज्ञा स्वप्नानामधेयायाः सर्वकुटुम्बस्य मुकुन्दगोत्रोद्भवस्य धनञ्जयनामधेयस्याधर्मज्ञा स्कन्दनामधेयायाः सर्वकुटुम्बस्य शत्रुगोत्रोद्भवस्य वीरवेङ्कटसत्यनारायणनामधेयस्याधर्मज्ञा वेङ्कटवाणनामधेयायाः सर्वकुटुम्बस्य चण्डीश्वरगोत्रोद्भवस्य सुधाकरनामधेयस्याधर्मज्ञा गीतानामधेयायाः सर्वकुटुम्बस्य चिन्मारगोत्रोद्भवस्य वेङ्कटसायिसुधानामधेयस्याधर्मज्ञा कपिभवानामधेयायाः सर्वकुटुम्बस्य वेचन्द्रगोत्रोद्भवस्य अद्वैतनामधेयस्याधर्मज्ञा यशस्विनामधेयायाः सर्वकुटुम्बस्य सात्पाणिगोत्रोद्भवस्य श्रीनिवासनामधेयस्याधर्मज्ञा सन्ध्यानामधेयायाः सर्वकुटुम्बस्य गोत्रोद्भवस्य पुलैनामधेयस्याधर्मज्ञा उषानामधेयायाः सर्वकुटुम्बस्य आत्रेयगोत्रोद्भवस्य राजन्यशर्वनामधेयस्याधर्मज्ञा भवानीनामधेयायाः सर्वकुटुम्बस्य गोविन्दमहर्षिगोत्रोद्भवस्य सम्मेनामधेयस्याधर्मज्ञा सुधाराणामधेयायाः सर्वकुटुम्बस्य चेलुलगोत्रोद्भवस्य राकेशरणामधेयस्याधर्मज्ञा सुधानामधेयायाः सर्वकुटुम्बस्य कैटवारगोत्रवती विजयलक्ष्मीनामधेयवती कैटवारगोत्रोद्भवस्य वैष्णवीनामधेयवती कैटवारगोत्रोद्भवस्य चेतननामधेयस्य सकुटुम्बस्य क्षेमस्थैर्यधैर्यजयभयामानो आरोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकामोक्ष चतुर्विधा फलपुरुषार्थसिद्ध्यर्थं श्री भवानी शंकर स्वामी अनुग्रह प्रसादार्थं श्री विरूपाक्ष स्वामी अनुग्रह प्रसादार्थं सर्वेषां भक्तजनानां श्री विरूपाक्ष स्वामी अनुग्रह प्रसादार्थद्वारा सर्वकार्येषु अखंड विजय सिद्ध्यर्थं चिंतित मनोवांछार्थसिद्ध्यर्थं श्री भवानी शंकर स्वामी दृश्या श्री भवानी शंकर स्वामी प्राप्त्यर्थं यथाहित रघुन्यासपूर्वक रुद्राभिषेकं करिष्ये तरंगा कलशाराधनं करिष्ये कलशं गन्धपुष्पाक्षरैरभ्यस्य कलहस्य मुखे विष्णुः कण्ठे रुद्रसमाश्रितः मूले रुद्रस्थितो ब्रह्मा मध्ये मा प्रवरास्मृताः वक्षोर्धामरा सर्वे सप्तद्वीपावसुन्धरा ऋग्वेद यजुर्वेद सामवेद अथर्वणः अङ्गैः श्रीदास्तवते कलशां समाश्रिताः ॐ आकलशेषुधामविद्देवहिस्ते उक्ते यज्ञेषु लब्धते आपो वायुं सर्वं विश्वाभूतान्यावत् प्राणावानावत् पशवः नमो नमः स्मराणावो विराडाव स्मराणाव छन्दास्यावो ज्योति विष्यावो यतो विष्यावः सर्वा देवता आपो पूर्ववस्त्रावो गङ्गेर्वेशैव गोरामधस्वै नवपदे सिन्धुकावे युगले सिन्धुनिहितो आयान्तु श्री भवानी स्वामी अभिषेचनार्थं दुर्लक्षेकारकाः दुर्गेण पूजा दुर्यान् प्रोक्ष्य आत्मानं संप्रोक्ष्य अपवित्रः पवित्रो वा सर्वावस्थां गतोऽपि वा यस्करेत् पुण्डरीकाक्षं समाख्याक्षन्तरश्रुतिः आदौ निर्विघ्नेन प्रथमाप्यर्थं श्रीमहागणाधिपति प्रार्थनं करिष्ये ॐ गणानां त्वा गणपतिं नमामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्मूर्तिभिः श्रीर्धारं श्रीमहागणाधिपतये महाप्रार्थना नमस्कारान् समर्पयामि ॐ अथात्मानं शिवात्मानं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्काशं त्रिनेत्रं पञ्चवक्त्रं दशभुजं सर्वाभरणभूषितं नीलग्रीवं श्रीनागजनं नागं यज्ञोपवीतं नागाभरणभूषितं
व्याघ्रचर्मोत्तरीकं कमण्डलवक्षसूत्रधरं भयवरकरं शूलहस्तं ज्वलन्तं कपिलजटिरकं शिखामुद्योजधाग्रं बृहस्कन्धसमारूढा उमा देहार्दधाग्रम् अमृतेनामृतं हृष्टं दिव्यभोगसमर्पितं दीप्तेकदासमायुक्तं सुरासुरणमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययं सर्वव्यापकमीशानमृतं वै विष्णुरुदिनम् अथात्मदेवतास्थापयेत् प्रजने ब्रह्मादिष्टरो पादयोरष्टुष्टिष्टरो हस्तयोरष्टुष्टरो बाह्वोरष्टुष्टरो जठरे अग्निष्टिष्टरो हृदयेश्वरष्टिष्टरो कण्ठे मघवस्तिष्ठन्तो वक्त्रे सरस्वतीष्टरो नासिकयोरुपायस्तिष्टरो नयनयोश्चन्द्रादित्योरिष्टेतां कण्ठयोरश्नोरिष्टेतां ललाटे रुद्रास्तिष्ठन्तो मूर्ध्न्यादित्यास्तिष्ठन्तो सृजमहादेवस्तिष्ठरो शिखायां वामदेवस्तिष्ठरो पृष्ठे दिनागेरिष्ठरो प्रदर्शोरिष्ठरो पार्श्वयश्वासङ्करोतिष्ठेतां सर्वदोवारिष्ठरो तदोऽभिज्वालामाला प्रयोगास्तिष्ठन्तो सर्वे शृङ्गे सर्वा देवता यथास्थानं तिष्ठन्तो मां रक्षन्तु मम यजमानकं रक्षन्तु लोकान् रक्षन्तु ओम अग्निर्वे राजशिरः पार्वतये हृदयं मयि अहं हृदये अमृतं ब्रह्मणि वायुने प्राणे विदः प्राणो हृदये हृदयं मयि अहं हृदये अमृतं ब्रह्मणि सूर्यो मे चक्षुषिशिरः चक्षुर्हृदये हृदयं मयि अहं हृदये अमृतं ब्रह्मणि चन्द्रमा मे मनसशिरः मनो हृदये हृदयं मयि अहं हृदये अमृतं ब्रह्मणि दिशो मे श्रोत्रे शिराः श्रोत्रं हृदये हृदयं मयि अहं हृदये अमृतं ब्रह्मणि आपो मे वेदशिशिराः वेदो हृदये हृदयं मयि अहं हृदये अमृतं ब्रह्मणि पृथिवी मे शरीरे शिरा शरीरं हृदये हृदयं मयि अहं हृदये अमृतं ब्रह्मणि ओषधवनस्पतयो मे लोमदर्शिताः लोमान् हृदये हृदयं मयि अहं हृदये अमृतं ब्रह्मणि इन्द्रो मे हृदये शिरः कलं हृदये हृदयं मयि अहं हृदये अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि शिरः मूर्धा हृदये हृदयं मयि अहं हृदये अमृतं ब्रह्मणि ईशानो मे मन्यो शिरः मन्यहृदये हृदयं मयि अहं हृदये अमृतं ब्रह्मणि पुनर्म आत्मा पुनरायुरागादो पुनः प्रातः पुनरागो रमागादो वैश्वानरो रश्मिर्वाधानः अन्तस्तिष्ठत्वमृतस्य गोपाः एवं दिधालिङ्गमङ्गकृत्या एवं आत्मानतिरुत्याराधयेयुम् आराधयो मनुष्येष्वं शुद्धे देवासुरादिभिः आराधय भक्त्यात्मां मातृहामहेश्वरः स्वामी सर्वजगन्नाथयावत् पूजाधारकम् तावत्त्वं वै भावेन लिङ्गे स्वनिहितो आवाहितो भव स्थापितो भव संहितो भव संनिरुद्धो भव अवकण्ठितो भव प्रधीर ॐ त्रयं ब्रह्मयामहे सुगन्धं पुष्पवर्धनं गुरुवादिकविबन्धनां मृत्योर्मोक्षे नवदानादो श्रीविदुराग्रस्वामी नमः रत्नसिंहासनं समर्पयामि सद्यो जातं प्रवद्यान्त्यो जाताय नमो नमः पादयोः पाद्यं समर्पयामि भवेन वेनादिभवेभवस्मां हस्तयोः अर्घ्यं समर्पयामि भगवद्भवाय नमः मुखे आचमनीयं समर्पयामि वामदेवाय नमः स्नानम् ॐ शम्भवे नमः ॐ आपोहिष्ठानयोपवस्थान ऊर्जे दधाना महेरणाय चक्षुषे योगश्रमोरहस्तस्य भारदेहः योगीकुमारः अस्माकन्दमामगो यस्य क्षयाय जगतः आपो जलयथा जनः वामदेवाय नमः श्रीविरूपाक्षस्वामिने नमः स्नानं समर्पयामि ज्येष्ठाय नमः वस्त्रं समर्पयामि श्रेष्ठाय नमः गवीरं समर्पयामि रुद्राय नमः भस्मविलेपनं समर्पयामि कालाय नमः गन्धं समर्पयामि कलविकरणाय नमः अक्षरान् समर्पयामि बलविकरणाय नमः बिल्वदं समर्पयामि पुष्पं समर्पयामि बलाय नमः श्रीविरूपाक्षस्वामिने नमः धूपमाघ्रापयामि बलाय नमः धूपमाघ्रापयामि बलप्रदाय नमः श्रीविरूपाक्षस्वामिने नमः दीपं दर्शयामि सर्वभूतदमनाय नमः नैवेद्यम् गायत्र्यामे प्रोक्ष्या सत्यं प्रदन्ताद्येन प्रभञ्जानमस्मन्त्वावस्मरमसि प्राणोपान ज्ञानोदात्मानात्मानां मनोन्मनाय महताम्बूलात्यक्षरान् समर्पयामि मङ्गलनीराजनम् ॐ घोरेभ्यो सर्वेभ्यः नमस्ते श्रीविरूपाक्षस्वामिने
आचमनीयं समर्पयामि नमस्करोमि हर नमः पार्वतीपतये हर हर महादेव ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मा शिवो मे अस्तु सदा शिवो ओम आघात ओम भवन देवं तत्प्रयामि शिरवं देवं तत्प्रयामि ईशानं देवं तत्प्रयामि पशुरं देवं तत्प्रयामि रुद्रं देवं तत्प्रयामि उग्रं देवं तत्प्रयामि भीमं देवं तत्प्रयामि महान्तं देवं तत्प्रयामि भवस्य देवस्य वक्यन्तर्प्रयामि शिरवस्य देवस्य वक्यन्तर्प्रयामि ईशानस्य देवस्य वक्यन्तर्प्रयामि पशुदेवस्य वक्यन्तर्प्रयामि रुद्रस्य देवस्य वक्यन्तर्प्रयामि उग्रस्य देवस्य वक्यन्तर्प्रयामि भीमस्य देवस्य वक्यन्तर्प्रयामि महादेव देवस्य वक्यन्तर्प्रयामि ओम घोरेभ्यो सर्वदेभ्यो नमस्ते सर्वरूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मा शिवो मे अस्तु सदा शिवो आशास्ते यन्त्रमोधो आर्यमाधास्ते सुप्रजास्माधास्ते प्रजातस्यामाधास्ते उत्तरां देवयस्यामाधास्ते भोजोः विश्वनामाधास्ते दिव्यन्धामाधास्ते विश्वं प्रियमाधास्ते यदनेन विशाखास्ते तदस्यातदर्थ्यात् तस्मै देवाराधन्तां तदग्रदेवो देवेभ्यो वदे मयमग्नेर्मानुषाः इष्टं च वीतं च उदयनमोऽध्यापा पृथिवी अगम्भस्मारां यजगतिर्कामस्येदं च नमो देवेभ्यः उत्तरश्चण्डीश्वराय नमः शिवनिर्वाल्यं जुह्या राम नमः शिवाय ह्रीं नमः शिवायै अथ पञ्चामृतस्नानम् ॐ आज्ञायस्वसवेदे विश्वतस्वमपुष्टयं भवाभागस्य सङ्गते श्रीविरूपाक्षस्वामिने नमः क्षीरेण स्नपयामि ओम आवाहिष्ठामयोगस्थानपूज्यधाना महेरणाय चक्षुषे योगशिवरमोहस्तस्य भारदेहः सदीर्घमार्गः अस्माकङ्गमामगो यस्य क्षया जन्मथा आपो जनयथा जनः ओम दधिग्रामोगारजं विष्णोरश्वस्य राजनः स्वरभिनो मुखाकरत्मणः योगं शिलारजतो श्रीविरूपाक्षस्वामिने नमः तथ्नास्नपयामि ओम आवाहिष्ठामयोगस्थानपूज्यधाना महेरणाय चक्षुषे योगशिवरमोहस्तस्य भारदेहः सदीर्घमार्गः अस्माकङ्गमामगो यस्य क्षया जन्मथा आपो जनयथा जनः शुक्रमसिद्ध्योतिरसिदेवो वस्त्रविदोत्पनात्तच्छित्तेन पवित्रेण वसो सूर्यस्य रश्मिभिः श्रीविरूपाक्षस्वामिने नमः आद्येन स्नपयामि ओम आवाहिष्ठामयोगस्थानपूज्येन महेरणाय चक्षुषे योगशिवरमोहस्तस्य भारदेहः सदीर्घमार्गः अस्माकङ्गमामगो यस्य क्षया जन्मथा आपो जनयथा जनः ओम मधुवातावतायदेव दक्षिणं त्रिसिन्धवः माद्वेगेन सन्पोषधेः मधुरक्तमुदोषधमधुमत्वाप्तिरगुण्डयः मधुद्यौरस्नाप्तिना मधुमान्नो वनस्पतिर्मधुमागुण्नस्तु सूर्यः माद्वीर्गापो भवन्तः श्रीविरूपाक्षस्वामिने नमः मधुना स्नपयामि ओम आवाहिष्ठामयोगस्थानपूज्यधानः महेरणाय चक्षुषे योगशिवरमोहस्तस्य भारदेहः सदीर्घमार्गः अस्माकङ्गमामगो यस्य क्षया जन्मथा आपो जनयथा जनः ओम स्वादुपवस्पदिव्याय जन्मने स्वादुरिन्द्राय स्वहवे नाम्ने स्वादुर्मित्राय वरुणाय वाजवे बृहस्पतये मधुमागुन्तराभ्यः श्रीविरूपाक्षस्वामिने नमः शर्करया स्नपयामि ओम आवाहिष्ठामयोगस्थानपूज्यधानः महेरणाय चक्षुषे योगशिवरमोहस्तस्य भारदेहः सदीर्घमार्गः अस्माकङ्गमामगो यस्य क्षया जन्मथा आपो जनयथा जनः ओम गन्धद्वारान्तरादर्शान्त्यपुष्टाङ्गरीशिनीम् ईश्वरीकुं सर्वभूतानां तामिहो वह्वये श्रियम् अप्सरस्त्रियो गन्धो गन्धर्वेषु जयत्यथः दैवो यो मादृशो गन्धस्तमा गन्धस्वरभिर्जुषतां श्रीविरूपाक्षस्वामिने नमः गन्धोदकेन स्नपयामि
अक्षतोरकम् ॐ आजने देवराजने पूर्वारोहं दृष्मीः तदाष्टकुण्डलीकानिसमुद्रस्य गृहाणि श्रीविरूपाक्षस्वामिने नमः अक्षतोरकेण स्मरामि पुष्पोरकम् ॐ यो वां पुष्पं वेद पुष्पवान् प्रजावान् वशवान् भवति चन्द्रमा वां पुष्पं पुष्पवान् प्रजावान् वशवान् भवति श्रीविरूपाक्षस्वामिने नमः पुष्पोरकेण स्मरामि भस्मोरकम् ॐ मानस्तोकेन जीवानायुष्मानो घोषमानुष्यशरीरिषः वीरान् मानवप्रभावितभेदविष्मन्तोर्वधामधेवदे श्रीविरूपाक्षस्वामिने नमः भस्मोदकेन स्मरामि बिल्वोदकम् ॐ मानो महान्तमदमानोर्भगं मानोक्षन्दमदमानोक्षिणं मानवधेन्द्रमोदमात्रं प्रजामानस्तनवोरुदरीक्षः श्रीविरूपाक्षस्वामिने नमः बिल्वोदकेन स्मरामि सुवर्णोरकम् ॐ तत्सुवर्णकं हिरण्यमभवतु तत्सुवर्णस्य हिरण्यस्य जन्म य एवं सुवर्णस्य हिरण्यस्य जन्म वेद सुवर्ण आत्मना भवति श्रीविरूपाक्षस्वामिने नमः सुवर्णोरकेण स्मरामि रुद्राक्षोरकम् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षेयमामृतात् श्रीविरूपाक्षस्वामिने नमः रुद्राक्षोरकेण स्मरामि अधमलामकर्षस्नानम् ॐ आपोहिष्ठामयोभुस्तानपूर्जेकसाधना महेरणाय चक्षुषे योगश्रवणोर्हस्तस्य भारतदेहः सदीर्घमानः अस्मारङ्गमानभोजस्य क्षया विजन्मथा आपो जनयथा जनः हिरण्यवर्णाभृतजन्मारकायाजातकस्य भोजास्त्रिन्द्रः अग्नीयागर्भं ददेविरूपास्तानः वश्यग्रस्योनावदन्तो या समुद्राजावरणोजाद्वध्ये सत्यां कृते अवश्यञ्जनानाम् अधश्च दस्य योगा अवयास्तानः वश्यग्रस्योनावदन्तो शिवेन चक्षुषावश्यरामशिवया तनवोपस्पृशदोत्पदम्मि सतताकम् अग्निकुं रक्षुषदो उदेवो वैवत्योपनमो जोनिधत्ता श्रीविरूपाक्षस्वामिने नमः मलाकर्षस्नानं समर्पयामि ॐ अस्य श्रीरुद्राध्याय वैष्णवमन्त्रस्य अघोर ऋषिः अनुष्टुप्-छन्दः सङ्कर्षमूर्तिस्वरूपो योगसामादित्यः परमपुरुषः स एष देवरुद्रो देवता अग्नि कर्मष्टकायाग्नि एकरुद्राभिषेचने योगः एका गायत्री छन्दः तिस्रोऽनुष्टुभः तिस्रः पङ्कजः सप्तानुष्टुभः देवत्यौ परमेश्वरी श्रीसाम्बसदाशिवप्रसादित्यर्थे यते योगः अग्निहोत्राभ्यां ॐ दर्शवर्णमासाभ्यं ॐ चातुर्मास्याभ्ये मध्यमाभ्यां नमः ॐ निरूढवशुन्धात्मेनामिकाभ्यां नमः ॐ ज्योतिष्ठोमात्मे कृष्णिकाभ्यां नमः ॐ सर्वकर्तात्मे कर्मकरवृष्टाभ्यां नमः अग्निहोत्रात्मे हृदयाय नमः ॐ दर्शवर्णमासात्मे धृते स्वाहा ॐ चातुर्मास्यात्मे शिखायै वषडो ॐ निरूढवशुन्धात्मे कवचाय हुं ॐ ज्योतिष्ठोमात्मे प्रजाय औषडो ओम सर्वकर्तात्मे अस्माय भूर्भुवस्वरो निर्बन्धाज्ञानं అందరూ కూడా మనసులో నమశివాయ అనుకుంటూ ఉండండి. ఓం ఆపాకారభస్తరాంతభవత్ బ్రహ్మాండమావిష్కృత్యోడిస్మాంకలింగమో నిరసత్పూర్ణేంద్రవాంతామృతైః అస్తో కాలకమేకమీశమనిశం రుద్రావాకాన్ జపన్ ధ్యాయే దీప్సిద్ధయేంద్రవరం విప్రోభ్యంచేక్షం ब्रह्माण्डव्याप्तदेहाभसदेहवरुजाभासमानाभुजङ्गैः कण्ठीकाराः कवर्ताः कलितशिष्कलाश्चन्द्रगोलङ्गहस्ताः रक्ष्या रुद्राक्षमाला सुललितवशशाभवामूर्तिभेदाः रुद्राश्रीरुद्रसूक्तप्रकटितविभवाः प्रयच्छन् सौख्यम् ॐ शञ्चमे विष्टमे प्रियञ्चमे रामश्चमे कामश्चमे सौमनश्चमे भद्रञ्चमे श्रेयश्चमे वस्यश्चमे यशश्चमे भगश्चमे द्रवञ्चमे इन्द्रात्मे शर्तात्मे क्षेमश्चमे युधिष्ठमे विष्णुञ्चमे महश्चमे ब्रह्मिच्चमे ज्ञातञ्चमे सोष्टमे प्रसोष्टमे सीरञ्चमे रजश्चमे अमृतञ्चमे यक्ष्मञ्चमे नामयञ्चमे दीपावश्चमे दीर्घायुक्तञ्चमे नमित्रञ्चमे भयञ्चमे
पंचमे पंचमे दुर्धांचमे सुतंचमे ओम शांति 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 श्री विरूपाक्षस्वामी नमः ध्यायामि सत्यो जातं प्रत्यहत्यो जाताय वै नमो नमः पादयोः पाद्यं समर्पयामि भवे भवे राज भवे भवस्वान् हस्तयोः अर्घ्यं समर्पयामि भवोत्तमाय नमः मुखे आसनीयं समर्पयामि वामदेवाय नमः स्नानं शम्भवे नमः ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवभुतो देशदे नमः नमस्ते अश्वधन्वने बाहुभ्यामुदते नमः या देहिश्चिरतमा शिवं बभूवते धनुः शिराशरज्ञायात तदजानोर्तरुणया यातेर्दशिवा तनोरघोरापारनाशिनी तया नस्तर्वाचन्दमया गिरिशन्ताभिनाकशीः या विषं गिरिशन्तहस्ते विवर्ष्यस्तवे शिवाङ्गिरित्रदाङ्गरुमाहिं सेः पुरुषं जगतो शिवे नवतिसात्मा गिरिशाच्छादरामसि यथा नस्तर्वमित्यगरयक्ष्मगुं सुमनासदो अध्यभवजदधि भक्ता प्रथमो नैन्योऽभिषको अहेकश्सर्वाणां जम्भयत् सर्वाणाश्चयाधाम्यः असो यस्ताम्रो अरुणोदमभ्युस्तुमङ्गलः ये क्षेमाकं रुद्राभिरो दक्षिणाः सहस्रशो वै शापं मेडयीमहे असौ यो प्रसर्पजैरग्रीवो विरोहितः उदैनं गोपाभिसन्दनुसन्दरहार्यः उदैनं विश्वाभूतार्थदृष्टोमृडयाजलः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय वीढुषे अथो ये अस्ति सत्त्वामोहं तेभ्यो कर्णमः प्रमुञ्चधन्वनस्मभयोराप्तियोध्यां याश्च देहस्य शवः पराता भगवोपा अवरप्यसमस्त्वकं सहस्राक्षशते निषेधेयानामघाशोरस्मनाभवा विद्यन्धनः प्रवर्तिनमशर्योपानवागुं मुदा अनेशन्दस्येषवः अनभोरस्य निषङ्गतिः याते हेतुर्मेढुष्टमहस्ते बभूव देशनो नयास्मान् विश्वदस्मयक्ष्मया परिभुजा नमस्ते अस्मायुधायानामदायुक्तवे उभाभ्यां तदे नमो बाहुभ्यां प्रसन्नने परिदेशन्नो हेतरस्मान्नक्त्वविश्वतः अथोय विशुद्धिस्तवारे अस्मन्निधेहिनं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकार्तिकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ नमो हिरण्यवाहवे श्रीराज्ञेशान्तरये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः स्वस्तिञ्जनाय तुषीवदेवहीनां पदये नमो नमो स्वद्भुजाय विद्याजनेन्द्राणां पदये नमो नमो हरिकेशायोपवेजने पुष्टानां पदये नमो नमो भवस्य हेतेन्द्रां पदये नमो नमो रुद्राय दाविने क्षेत्राणां पदये नमो नमः सूरायाज्ञायमनानां पदये नमो नमो रोहिताय स्पदये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पदये नमो नमो भुवन्तये कार्यवस्तदाय औषधीनां पदये नमो नमः उच्चैर्घोषाय ग्रन्थय देवतीनां पदये नमो नमः कृत्स्नवीता यथा परिहृतानां पदये नमः ॐ नमस्तः रामाय व्याजनां व्याधिनीनां पदये नमो नमः प्रभुभाय विशङ्किने स्तेनानां पदये नमो नमो विशङ्किनविशुधिमतिरस्कराणां पदये नमो नमो वञ्चरे परिवञ्चरे स्तायोनां पदये नमो नमो निषेदने परिचरायान्यानां पदये नमो नमः प्रकामिभ्यो विभागं सत्यामुष्टरां पदये नमो नमो शिवभ्यो रक्तं जलद्रियः प्रग्रन्थानां पदये नमो नमः पुष्केशिनी गिरिचराय प्रविञ्चानां पदये नमो नमः ईशमभ्यो धनभावेभ्यश्च वो नमो नमः आदन्धानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यद्भियश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्तवभ्यो डागभ्यश्च वो नमो नमः स्तिष्ठभ्यो धावभ्यश्च वो नमो नमः स्तवाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽष्टमदिभ्यश्च वो नमः नमो नमः व्याधिनीभ्यो वृद्धन्तेभ्यश्च वो नमो नमः उपकराभ्यश्च हरिभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सवदिभ्यश्च वो नमो नमो प्रादेभ्यो प्रातवदिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विष्णुरूपेभ्यो